नमस्सर्वेभ्यः। अस्मिन् लघुसिद्धान्तकौमुदी सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। स्तोश्चुनाश्चुः ष्टुनाष्टुः न पदान्ताट्टोरनां तोषि शात् यरोनुनासिकेनुनासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां झलाञ्जश्छशि अभ्यासे चर्च खरि च वावसाने अणोप्रगृह्यस्यानुनासिकः अनुस्वारस्य ययि परसवर्णः वा पदान्तस्य तोर्लि उदस्थास्तम्भोः पूर्वस्य झयोः षष्ठोटि हलोयमाञ्यमिलोपः झरोझरि सवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् अ अ लघुसिद्धान्तकौमुद्याः हल्सन्धिप्रकरणे मध्ये स्मः। तत्र केषाञ्चन हल्सन्धीनां सूत्राणि अस्माभिः अधीतानि। किञ्चिदिव पुनरावर्तनं कृत्वा अग्रे सरामः। प्रथमः सन्धिः अस्माभिः अधीतः जष्ट्वसन्धिः। झलाञ्जशोन्ते इति जष्ट्वसन्धिविधायकं सूत्रम्। इदं सूत्रं त्रिपाद्याम् आदौ अष्टमाध्यायस्य द्वितीयपादे एव वर्तते इत्यतः प्रायः अयमेव सन्धिः आदौ भवति। यदि पदान्ते अस्माभिः हल् सन्धिः क्रियते तर्हि प्रायेण जष्ट्वस्य प्रसक्तिः भवति। अतः त्रिपादीक्रमे झलाञ्जशोन्ते इति सूत्रमेव आदौ प्रवर्तते। अस्य प्रवृत्त्यर्थं किमपि निमित्तं नापेक्ष्यते। अर्थात् अग्रे यः कोऽपि वर्णः भवतु पदान्ते विद्यमानस्य झलः स्थाने जश् भवति इति सूत्रार्थः। अतः अग्रे विद्यमानं वर्णम् अनपेक्ष्य जष्ट्वसन्धिः प्रवर्तते। अग्रे विद्यमानः वर्णः खर् वर्णः अस्ति चेत् अग्रे चर्त्वसन्धिः अपि भवति। नो चेत् जष्ट्वस्य अर्थात् तृतीयवर्णस्यैव श्रवणं भवति। स्वरे मृदुव्यञ्जने परे चर्त्वं न भवति। अतः वर्गतृतीयस्य प्रायेण श्रवणं भवति। यदा तु अग्रे खर् वर्णः खफ छठथ चटत कप शषस एते वर्णाः सन्ति चेत् खरिच इति सूत्रेण चर्त्वसन्धिः भवति। अतः हल्सन्धेः अन्येषां हल्सन्धीनाम् अध्ययनात् पूर्वम् एतत् सन्धिद्वयम् अस्माभिः अधीतम्। यत्र यत्र सम्भवः अस्ति अर्थात् श्चुत्वसन्धिः यथा अस्माभिः दृष्टं सच्चित् इत्यत्र सत् चित् इति स्थिते आदौ झलाञ्जशोन्ते इत्यनेन जष्ट्वं भवति। ततः स्तोश्चुनाश्चुः इति श्चुत्वं पुनः खरिच इति चर्त्वम्। अतः सन्धित्रयमपि तत्र भवति किन्तु प्राधान्येन तत्र श्चुत्वम् इति अस्माभिः अभिज्ञानं क्रियते। So these Jashtva and Chartva
they are like default. They come in combination with most other hal sandhis that we see. तृतीयः सन्धिः अस्माभिः अधीतः श्चुत्व सन्धिः ततश्च ष्टुत्व सन्धिः। एतत् सम्बद्धानि पञ्चसूत्राणि सन्ति, क्रमशः एव सन्ति त्रिपाद्याम्। अन्ते अष्टमाध्यायस्य चतुर्थपादे स्तोश्चुनाश्चुः ष्टुनाष्टुः न पदान्ताट्टोरणां तोः षि शात् इति पञ्चसूत्राणि। तत्र स्तोश्चुनाश्चुः इत्यनेन श्चुत्वसन्धिः विधीयते, अतः श्चुत्वविधायकं सूत्रं स्तोश्चुनाश्चुः इति। ष्टुनाष्टुः इति सूत्रेण ष्टुत्वसन्धिः विधीयते, ष्टुत्वविधायकम् इदं सूत्रम्। अन्यानि त्रीणि सूत्राणि निषेधसूत्राणि। श्चुत्वे ष्टुत्वे वा प्राप्ते एतैः निषिध्यते। न पदान्ताट्टोरणां तोषि इति सूत्रद्वयेन ष्टुत्वस्य निषेधः क्रियते, शात् इति सूत्रेण श्चुत्वस्य निषेधः क्रियते इति विवेकः। तत्र स्तोः श्चुनाश्चुः, श्चुनाष्टुना इति उभयत्र तृतीया विभक्तिः प्रयुक्ता अस्ति, अतः पूर्वं परम् इति उभयं सम्भवति। स्तोः इति स्थानि सकारस्य तवर्गस्य वा स्थाने श्चुनायोगे श्चुः भवति, ष्टुनायोगे ष्टुः भवति। श्चुत्वसन्धौ शकारः चवर्गो वा आदेशः भवति, सकारस्य शकारः तकारस्य चकारः इति। एवं ष्टुत्वसन्धौ सकारस्य मूर्धन्यषकारः तकारस्य टकारः इत्यादि आदेशाः भवन्ति। उदाहरणानि प्रायः ज्ञातानि एव। रामस् शेते इति स्थिते सकारस्य शकारे रामश्शेते। सच्चित् सत् चित्, तत्र यथा मया उक्तं त्रिपादीक्रमः अनुसर्तव्यः। आदौ सद् चित् झलाञ्जशोन्ते इति जष्ट्वं भवति। ततः स्तोश्चुनाश्चुः इत्यनेन श्चुत्वे सज् चित्, जकारस्य खरिच इत्यनेन चर्त्वे सच्चित् इति रूपं सिद्ध्यति। रामस् षष्ठः, तत्रापि सकारस्य षकारादेशः ष्टुनाष्टुः इत्यनेन। रामस् टीकते इत्यत्र रामश् टीकते, तत्रापि षकारादेशः भवति। न पदान्तात् टोः इति निषेधः। पदान्ते टवर्गः अस्ति चेत्, यथा षट्, तत्र वस्तुतः षड् चर्त्वात् पूर्वं षड् इत्यस्ति, षड् ते, षड् सन्तः। पदान्ते टवर्गः अस्ति चेत् तस्मात् परस्य ष्टुत्वं न भवति। वस्तुतः टवर्गः अस्ति, तवर्गः अस्ति चेत् तवर्गस्य स्थाने टवर्गादेशः स्यात्, किन्तु अत्र न पदान्तात् टोः इति निषेधः अस्ति इत्यतः ष्टुत्वं न भवति। षट् ते, षट् सन्तः इति उदाहरणं भवति। तोः षि इत्यनेनापि ष्टुत्वनिषेधः क्रियते, तवर्गस्य षकारे परे। तत्र न पदान्तात् टोः इत्यत्र पूर्वं टवर्गः अस्ति, ततः सकारः अथवा तवर्गः अस्ति। अत्र तु पूर्वं तवर्गः अस्ति, अग्रे षकारः भवति। तादृशस्थितौ ष्टुत्वं न भवति। सन् षष्ठः, अत्र नकारस्य णकारः न भवति इत्यर्थः। अन्ते शात् इति श्चुत्वनिषेधं बोधयति। प्रश् नः, तत्र शकारात् परस्य नकारस्य शात् परस्य चुत्वं न भवति इत्यतः तत्र श्चुत्वनिषेधः भवति। एवं श्चुत्वसन्धिः ष्टुत्वसन्धिः अधीतः। अग्रे अस्माभिः
अनुनासिकसन्धिः अधीयते। अनुनासिकसन्धि विधायकं सूत्रमस्ति यरोनुनासिकेऽनुनासिको वा इति। तत्रैव अस्ति श्चुत्वं ष्टुत्वं समाप्य झटिति अनुनासिकसन्धिसूत्रं विद्यते यरोनुनासिके अनुनासिको वा इति। न पदान्ताट्टोरणाम् इत्यतः पदान्तात् इति अनुवर्तते। अतः पदान्तात् इति पञ्चमी। अस्मिन् सूत्रे तु यरः विशेषणम्, अतः षष्ठी विभक्त्या विपरिणमते। पदान्तस्य यरः, पदान्ते यः यर्वर्णः विद्यते तस्य स्थाने अनुनासिके इति सप्तमी। अनुनासिके परे अनुनासिकः, अनुनासिकवर्णः आदेशः भवति। वा इति अव्ययं विकल्पेन भवति इत्यर्थः। अयं वैकल्पिकः सन्धिः। The sandhi itself is optional. So yarah padantasya anunasike pare anunasikah va syat iti sutrarthah atyantam saralah eva. Anunasikah namakah संज्ञा सूत्रम अधीतम मुखनासिका वचनोनुनासिकः इति। मुखसहित नासिकया उच्चार्यमाणः वर्णः अनुनासिकसंज्ञः भवति। अत्र विशिष्य ञ वर्गपञ्चमाः तेषामेव अत्र प्रसक्तिः। स्वरेषु अपि अनुनासिकाः भवन्ति, किन्तु अत्र तादृश स्वराणां प्रसक्तिः न भवति। So in the context of anunasika sandhi, anunasika means the fifth letter of the varga. So yar iti pratyaharah atra uchyate. Yar ityukte vastutah hakaram vihaya sarvani vyanjanani. Haya varat ityatrapi hakarah tyaktah. Shashasar पर्यन्तं प्रत्याहारः। हल् हलः हकारोऽपि त्यक्तः। अतः यर् इत्युक्ते हकारं विहाय सर्वाणि व्यञ्जनानि अत्र प्रत्याहारे अन्तर्भवन्ति। तथापि अयं सन्धिः वर्गीयव्यञ्जनानां विषये एव भवति। अत्र यर् ग्रहणम् उत्तरार्थम्। अग्रे सूत्रं भवति अचोरहाभ्यां द्वे अनचि च इत्यादि सूत्राणि सन्ति। तेषु सर्वेषां यर्वर्णानाम् उदाहरणानि लभ्यन्ते। So the purpose of using yar, actually in this sandhi only vargiya vyanjanas take part, but Panini takes a wider pratyahara just so that he can reuse it for the later sutras. In this particular sandhi only vargiya vyanjanas take part. Okay. So vargiya vyanjananam vishaye eva pravartate. Vargiya vyanjananam sthane varga panchamaha adeshaha bhavati. Tatrapi padante iti uktam. Padantam asti chet prayena jashtvam bhavatyeva. So jashtvam पूर्वमेव अस्ति इत्यतः प्रायेण सर्वत्र जष्ट्वं कृत्वा ततः अनेन सूत्रेण वर्गतृतीयस्य वर्गपञ्चमः आदेशः भवति इति सरलतया अवगन्तुं शक्यते। पदान्तः यर्वर्णः, पदान्तस्य यरः स्थाने, अनुनासिके परे, अनुनासिके इति सप्तमी, यर् वर्णस्य स्थाने अनुनासिकः। कः अनुनासिकः भवति? अन्तरतमः। स्थाने अन्तरतमः इत्यनेन तस्य वर्गस्य पञ्चमवर्णः। यः यर्वर्णः अत्र स्थानी अस्ति तस्यैव वर्गस्य पञ्चमः वर्णः अनुनासिकः आदेशः भवति। उदाहरणं पश्यामः। एतद् मुरारिः इत्यस्ति। एतत् शब्दः दकारान्तः। तत्र
दकारः पदान्ते विद्यमानः यर् वर्णः, मुरारिः इत्यत्र मकारः अनुनासिकः, दकारस्य स्थाने नकारः, दकारः तवर्गवर्णः, दन्त्यः, दन्त्यः अनुनासिकः, नकारः आदेशः भवति। मकारे परे दकारस्य स्थाने नकारादेशः। तत्र निमित्तभूतः अनुनासिकः यः कोऽपि भवितुमर्हति. So the letter which follows can be the anunasika of any varga. That does not matter. The adesha is antaratama. Adeshah tasyaiva vargasya panchamah bhavati. Nimittam tu yatkimapi bhavitum arhati. Etad na etanna इत्यपि भवितुम् अर्हति. अतः दकारस्य स्थाने नकारादेशः यरोनुनासिके अनुनासिको वा इत्यनेन वा इति उक्तत्वात् वैकल्पिकः आदेशः. अर्थात् आदेशे कृते एतन्मुरारिः इति रूपम्, आदेशः न क्रियते चेत् एतद्मुरारिः इति रूपम्. इदं संहितायां सत्याम् अपि आदेश विकल्पः. This is not samhita bhavaha. I mean having samhita and having no samhita. Ayam samasaha chedapi tatra sandhihi eva vikalpena diyate ityatah etan murarihi etad murarihi iti rupadvayam bhavitum arhati. अन्यानि उदाहरणानि पश्यामः. वाक् नः इत्यस्ति. तत्र वाक् इत्यस्य झलाञ्जशोन्ते इत्यनेन जष्ट्वे वाग् नः इति भवति. इदानीम् अयं पदान्ते यर् वर्णः तस्य नकारे परे गकारस्य ङकारः कवर्गस्य पञ्चमः ङकारः आदेशः भवति. वाङ्नः यरोनुनासिके नुनासिको वा इति सूत्रम्. वाङ्नः इति एकं रूपम्. यदि अनुनासिकादेशः न क्रियते वाग्नः इत्यपि भवति. उभयं रूपं साधु. वाङ्नः वाग्नः बहुत्र क्रियते. यद्यपि रूपद्वयं शुद्धं, सामान्यतः अनुनासिकयुक्तं रूपमेव श्रूयते, बहुत्र उपयुज्यते. वाङ्मे, वाङ्मे मनसि प्रतिष्ठिता इत्यादिषु वाक् मे, वाङ्मे, वाङ्मयं, वाङ्मयम् इत्यत्र तु अग्रे वार्तिकमस्ति. एवं बहुत्र अयम् आदेशः भवति. वाङ्नः वाग्नः इति रूपद्वयम्. अनुनासिकादेशः क्रियते चेत् वाङ्नः इति रूपं, न क्रियते चेत् वाग्नः इत्येव रूपं भवति. शश मुखः अत्यन्तं प्रसिद्धम् उदाहरणं. तत्र झलाञ्जशोन्ते इत्यनेन जष्ट्वे कृते षड् मुखः षकारस्य डकारः भवति. डकारस्य मकारे परे अनुनासिकादेशे कृते षण्मुखः इति भवति. वस्तुतः सूत्रदृष्ट्या षड्मुखः इत्यपि साधुः. अतः व्याकरणशास्त्रदृष्ट्या षण्मुखः षड्मुखः इति रूपद्वयम् अपि भवति. किन्तु भाषायां षण्मुखः इत्येव श्रूयते. Always grammar is just a guideline. We have to always follow the actual language. भाषायां कथं प्रयोगः अस्ति. केवलं सूत्रमस्ति इत्यतः अस्माभिः षड्मुखः इति प्रयोगः सर्वत्र न करणीयः. यतोहि अत्यन्तं प्रसिद्धिः षण्मुखः इत्यस्य एव अस्ति. शास्त्रेण उभयोः साधुत्वं दीयते,
किन्तु अनुनासिकयुक्तस्यैव रूपस्य प्रयोगः आधिक्येन दृश्यते इत्यपि सत्यम्। एवमेव जगत् माता इत्यस्ति, तत्रापि जगद् माता झलाञ्जशोन्ते इत्यनेन जष्ट्वं भवति। ततः अनुनासिके कृते जगन्माता, अत्रापि जगद्माता इति भवति, किन्तु प्रायेण श्रवणेनैव अस्माकमेव क्लेशः इति भाति, तत्र किमपि सम्यक् नास्ति इति। अत्रापि तथैव व्याकरणदृष्ट्या उभयं शुद्धं, किन्तु प्रयोगः जगन्माता इत्येव। प्रायः कुत्रापि जगन्माता इति प्रयोगः न क्रियते। अतः प्रयोगशरणाः वैयाकरणाः इति सर्वदापि स्मर्तव्यम्। अनुष्टुभ न, तत्र भकारस्य झलाञ्जशोन्ते इत्यनेन जष्ट्वे बकारः, तस्य अनुनासिके कृते अनुष्टुम्न इति रूपं भवति। यदि न क्रियते तर्हि अनुष्टुब्न। उभयं शुद्धम्, अनुष्टुम्न अनुष्टुब्न इति उभयं प्रयोक्तुं शक्यते। एवञ्च यरोनुनासिकेऽनुनासिको वा इति सूत्रेण वर्गीयव्यञ्जनानां पदान्ते विद्यमानानां वर्गीयव्यञ्जनानाम् अनुनासिके परे अनुनासिकादेशः विधीयते। तत्र एकं वार्तिकं विद्यते, प्रत्यये भाषायां नित्यम् इति। अनुनासिकः वा इति सूत्रेण अनुनासिकादेशः विकल्पेन दर्शितः, किन्तु नित्यं भवति। कुत्र नित्यं भवति? भाषायां। व्याकरणे छन्दसि भाषायाम् इति उभयम् उच्यते। पाणिनीयं व्याकरणं वैदिकं लौकिकम् इति उभयं भवति, अर्थात् वैदिकशब्दानां तथा लौकिकशब्दानाम् अन्वाख्यानं करोति पाणिनीयव्याकरणं। तत्र कानिचन सूत्राणि वेदेषु एव प्रवर्तन्ते, तत्र छन्दसि इत्युच्यते। गोर्यूतौ छन्दस्युपसंख्यानम् इत्यादि। कानिचन सूत्राणि अथवा वार्तिकानि लौकिकभाषायामेव उपयुज्यन्ते, तत्र भाषायाम् इति प्रयुज्यते। So the bhasha here does not just mean a language, it means a non-Vedic usage. सर्वत्र व्याकरणे छन्दसि इत्युक्ते वेदेषु वैदिकप्रयोगे इत्यर्थः। भाषायाम् इत्युक्ते अवैदिकम्, अर्थात् वेदात् भिन्ना या लौकिकभाषा अस्ति तस्याम् इत्यर्थः। एवं च इदं वार्तिकं भाषायां भवति। अस्माभिः प्रयुज्यमानं सर्वमपि लौकिकभाषा एव। तत्र नित्यम् अनुनासिकादेशः भवति। कदा भवति? प्रत्यये परे। प्रत्ययस्य अनुनासिकवर्णः परतः अस्ति चेत् तत्र नित्यम् अनुनासिकादेशः भवति इति वार्तिकस्य आशयः। अनुनासिकादौ प्रत्यये परे, when followed by a pratyaya beginning with an anunasika. पदान्तस्य यरः, पदान्ते यर्वर्णः अस्ति चेत् नित्यम् अनुनासिकादेशः भवति। कौ एतादृशौ प्रत्ययौ इति चेत् तत्र तद्धितप्रत्ययौ द्वौ प्रत्ययौ स्तः। मयट् इति प्रत्ययः अस्ति, मात्रच् इति प्रत्ययः अस्ति। उभौ अपि तद्धितप्रत्ययौ। So there are two tadhita pratyayas called mayat and matrach. So mayat ityatra takaraha itsamyakah, matrach ityatra chakaraha api itsamyakah. अतः प्रयोगे मय मात्र इति श्रूयते।
तत्र एतेषु प्रत्ययेषु परेषु प्रत्ययस्य आदौ अनुनासिकवर्णः अस्ति तत्र नित्यम् अनुनासिकादेशः भवति तन्मात्रम् इत्यस्ति तद् मात्र तत् शब्दात् मात्रच् प्रत्यये परे तन्मात्रम् इति रूपं भवति अत्र तद्मात्र इति रूपं न साधु so the purpose of this vartika is to deny sadhutva for tadmatra सूत्रेण विकल्पेन अनुनासिकादेशः क्रियते इत्यतः एतन्मुरारिः एतद्मुरारिः इति उभयं साधु भवति किन्तु यदि प्रत्ययस्य अनुनासिकवर्णः परतः अस्ति तर्हि अनुनासिकसहितं रूपम् एव साधु नित्यम् अनुनासिकादेशः भवति अतः तन्मात्रम् इति रूपं भवति तत्र मकारः कुतः आगतः इति न प्रष्टव्यं तत्र तद् मात्र इति प्रत्ययः तन्मात्र इति प्रातिपदिकं भवति अकारान्तं प्रातिपदिकं तस्य सर्वे प्रत्ययान्ताः प्रातिपदिकानि कृदन्ताः तद्धितान्ताः उभये अपि शब्दाः स्वातन्त्र्येण प्रयोक्तुं न शक्यन्ते केवलं तन्मात्र इति प्रयोक्तुं न शक्नुमः केवलं पाचक इति प्रयोक्तुं न शक्नुमः तत्र सुप् प्रत्ययानां योजनं करणीयं सुबन्तं कृत्वा एव प्रयोगः करणीयः अतः यद्यपि अत्र मात्र इत्यस्ति अत्र मात्रम् it is a fundamental understanding of the language tanmatra is the pratipadika tanmatram iti shabdah नपुंसकलिङ्गे पञ्चतन्मात्राणि इति अत्यन्तं प्रसिद्धानि पञ्चभूतानि तेषां सूक्ष्मरूपं पञ्चतन्मात्राणि इत्युच्यन्ते सो तन्मात्रम् इत्यत्र एकमेव रूपं भवति रूपद्वयं न भवति एवमेव चिन्मयम् अत्यन्तं प्रसिद्धः शब्दः चित्तमय वस्तुतः तत्र चित् शब्दः जष्ट्वे कृते चिद् इति भवति चिद् मय इति स्थिते अनेन वार्तिकेन प्रत्यये भाषायां नित्यम् इत्यनेन नकारादेशः नित्यं भवति चिन्मयं चिदेव चिन्मयम् इत्युच्यते that which is pure consciousness चित् इति शब्दः सत् चित् आनन्दः इत्युच्यते परब्रह्मणः स्वरूपं तत्र चित् इत्युक्ते चैतन्यं चैतन्यस्वरूपम् इत्यर्थः तत्र मयट् इति प्रत्ययः अस्ति अतः तन्मात्रं चिन्मयं चिन्मात्रम् इत्यपि भवति अन्ये अपि शब्दाः भवन्ति किन्तु प्रायेण एतत् प्रत्ययद्वयमेव भवति अन्ये प्रत्ययाः न भवन्ति तत्र केनचित् पृच्छ्यते मतुप् प्रत्ययः भवति वा इति मतुप् प्रत्ययः तु अस्ति किन्तु तत्र किं भवति इति चेत् मतुपः मकारस्य वकारादेशः भवति यदि व्यञ्जनं तत्र अस्ति मादुपधायाश्च मतोर्वः अयवादिभ्यः इति सूत्रमस्ति अतः यदि तद् शब्दात् मतु प्रत्ययः क्रियते तत्र तद्वान् इत्येव भवति मकारस्य वकारादेशः भवति न तु मकारः श्रूयते तच्च कार्यं पूर्वमेव अस्ति अतः मतुपः मकारः न भवति so it's a good question so can we have matup here the problem is that when there is a matup pratyaya the makara of matup itself undergoes a transformation to vakara so if you have for these words say tadvan chidvan ityeva bhavati tatra makarasya vakaradeshah bhavati atah tasya prasaktihi atra na bhavati
अन्ये प्रत्ययाः सन्ति चेत् स्यात्, इट् हेस् टु बी अ तद्धित प्रत्यय बिकास् आफ् द पदान्त। तत्र तद्धितेषु सुबन्तात् तद्धितोत्पत्तिः इत्यस्ति, अतः तत्र प्रत्ययः भवति। अन्ये प्रत्ययाः प्रायेण न सन्ति, मया अन्विष्टं, किन्तु ङसि प्रत्ययः तत्र ङसि इति सुप् प्रत्ययः अस्ति, तत्र ङकारस्य इत्संज्ञा भवति, प्रत्ययः तु तत्र केवलम् अस् इत्येव भवति, अतः तत्र अनुनासिकसन्धेः प्रसक्तिः नास्ति। इत्संज्ञकः अनुनासिकः अस्ति चेत् तस्य लोपः भवति, प्रत्ययस्य सः अनुनासिकवर्णः न श्रूयते, अतः तादृशप्रत्ययेषु न भवति। वाङ्मयम् इत्यपि अस्यैव उदाहरणं भवति। वाक्मयम् इत्यत्र तत्रापि मयट् इति प्रत्ययः, तत्र तद्धितप्रत्ययानां बहुधा अर्थाः भवन्ति। मयट् प्रत्ययस्यैव पञ्चशाः अर्थाः सन्ति, अतः अर्थः कः इति तत्तत् प्रसङ्गे ज्ञातव्यं भवति, किन्तु तत्रापि मयट् इत्येव प्रत्ययः वाङ्मयम् इत्यत्र। अस्तु, एवं च अनुनासिकसन्धेः एकं सूत्रम् एकं वार्तिकम्। यरोनुनासिकेनुनासिको वा इति सूत्रेण पदान्ते विद्यमानस्य यरः विकल्पेन अनुनासिकादेशः भवति। प्रत्ययस्य अनुनासिकः चेत् नित्यम् अनुनासिकादेशः भवति, प्रत्यये भाषायां नित्यम् इति वार्तिकेन। अग्रिमः सन्धिः अस्ति परसवर्णसन्धिः। तोर्लि इति सूत्रम्। तत्र अनुस्वारस्य ययि परसवर्णः इति सूत्रमस्ति। इदं सूत्रं वयं किञ्चित् अनन्तरं पठामः। इदमपि अस्ति, अस्मिन्नेव प्रकरणे अस्ति, किन्तु इदानीं तत्र तोर्लि इति सूत्रं स्वीक्रियते परसवर्णसन्धेः। परसवर्णः इति अनुवर्तते। तोः लि परसवर्णः इति त्रीणि पदानि। तोः इति षष्ठी एकवचनं, यथा स्तोः इत्यत्र सकार तवर्गयोः इत्युच्यते, अत्र तु केवलं तवर्गस्य। लि लकारे परे, लि इति ल शब्दस्य सप्तमी विभक्तौ एकवचनान्तं, लकारे परे परसवर्णः, परस्य सवर्णः आदेशः भवति। तवर्गस्य लकारे परे परसवर्णः इति सूत्रस्य अर्थः। तोः इति तु कु चु टु तुपु एते उदितः, उदित् अस्ति, तस्य षष्ठी तवर्गस्य स्थाने इत्यर्थः। लि लकारे परे परसवर्णः। परः कः अत्र इति चेत् लकारः एव परः। लकारस्य के सवर्णाः? द्वौ एव वर्णौ स्तः। लकारः अस्ति, अनुनासिकलकारः अस्ति, अतः एतयोः अन्यतरः आदेशः भवति। तवर्गस्य लकारे परे केवललकारः अथवा अनुनासिकलकारः आदेशः भवति इत्यर्थः। तत्र कथं निर्णयः? पुनः आन्तरतम्यात् त थ द ध एतेषु परेषु केवललकारः भवति, नकारस्य अनुनासिकलकारः आदेशः भवति इत्यर्थः। तवर्गस्य इति षष्ठी, लि लकारे परे परसवर्णः आदेशः भवति। बहु सरलः अयं सन्धिः वस्तुतः।
तद् लयः इत्यस्ति। तत्र दकारः तवर्गवर्णः, लकारः अग्रे विद्यते, तद् लयः। तवर्गस्य लकारे परे परसवर्णः इत्युक्ते अत्र लकारः एव आदेशः भवति। तल्लयः, लकारे परे दकारस्य स्थाने लकारादेशः भवति। तद् लयः, तल्लयः, तल्लीनः इत्यादि प्रयोगाः सन्ति। यत्र तु अनुनासिकः अस्ति नकारः, नकारस्य लकारे परे विद्वान् लिखति, तत्र तवर्गस्य लकारे परसवर्णः, अत्र अनुनासिकः अस्ति, अतः अनुनासिकलकारः विद्वाल् लिखति, विद्वान् लिखति इति भवति। अस्य लेखने सः अनुनासिकः प्रथमलकारस्य आकारस्य न। केचन किं कुर्वन्ति, अत्र विद्वा इत्यत्र आकारस्य उपरि चन्द्रबिन्दुः लिख्यते, सः अशुद्धः। तत्र आकारः अनुनासिकः नास्ति, अत्र लकारः। अत्र there is a font problem. I am not sure if you are able to see. The Chandra Bindu is on the first lakara. Vidval likhati. L iti kevala lakarah. L iti anunasika lakarah. Anunasika lakarah atra asti. Vidval likhati. Vidval likhati iti bhavati. केवलं नकारस्य अनुनासिकलकारः, अन्येषां तवर्गवर्णानां लकारः आदेशः भवति। अस्तु, is this sandhi optional? Not optional. नित्यं सन्धिः, अत्र विकल्पः नास्ति। संहिता अस्ति चेत् तत्र सन्धिः निश्चयेन करणीयः। संहितायां सत्यां सन्धिः नित्यः, अतः विद्वान् लिखति इत्येव भवेत्। पुल्लिङ्गः इति कैश्चित् पृच्छ्यते, सत्यं तत्रापि अनुनासिकलकारः अस्ति परसवर्णः, किन्तु तत्र नकारस्य परसवर्णः न, इदं सूत्रमपि न, तत्तु अनुस्वारस्य परसवर्णः। अग्रे वयं पठामः। परसवर्णसन्धौ सूत्रद्वयम् अथवा त्रयं भवति। तोर्लि इत्यनेन तवर्गस्य परसवर्णः अस्माभिः इदानीम् अधीतः। अग्रे अनुस्वारस्य परसवर्णः पठ्यते, तत्र पुल्लिङ्गः इत्यत्रापि परसवर्णसन्धिः एव। भगवल्लीला, सत्यं भगवत् लीला, भगवतः लीला इत्यत्रापि तत्रापि जष्ट्वं भवति, भगवद् लीला। ततः तोर्लि इत्यनेन लकारः भगवल्लीला। कुत्र अनुनासिकः कुत्र केवललकारः? स्थानी नकारः अस्ति चेत्, सो नकारः अस्ति चेत् अनुनासिकलकारः, नकारः नास्ति चेत् केवललकारः। अस्तु, वस्तुतः अत्र सन्धिद्वयं समाप्तम्। अत्र केवलम् अवगमनार्थं एकम् उदाहरणं प्रस्तूयते। लघुसिद्धान्तकौमुद्यां नास्ति इदं। तत्र बहूनां भ्रमः भवति, मृण्मयः वा मृन्मयः वा इति, तत्र किं युक्तम् इति प्रश्नः। बहुत्र दोषः अपि क्रियते, मृन्मयः वा मृण्मयः वा इति। अत्र इत्युक्ते पूर्वमपि उक्तं, पूर्वत्रा सिद्धम् इति यः असिद्धकाण्डः पाणिनिना निर्मितः, तस्य किं पवर् किम् इति ज्ञातुं
अस्माभिः बहुधा इत्युक्ते यथा यथा वयं व्याकरणस्य अध्ययनं कुर्मः तथा तथा ज्ञायते कथम् अत्यन्तं सूक्ष्मेक्षिकया महर्षिणा अस्य स्ट्रक्चरिंग कृतमस्ति इति बहुत्र ज्ञायते। आदौ तु केवलम् अस्तु पूर्वत्र सिद्धम् इति एकं सूत्रम् इति भावयामः, किन्तु भाषायाः साधुरूपाणां निष्पादने अस्य महान् प्रभावः भवति। अत्र उदाहरणार्थम् अत्र प्रदर्श्यते किं युक्तं यदि वयम् असिद्धत्वं जानीमः तर्हि अस्य उत्तरं वक्तुं शक्नुमः। तत्र मृण्मयः वा मृण्मयः वा इति प्रश्नः। प्रश्नस्य मूलं किम् इति ज्ञायते। सामान्यतः यत्र रेफः अस्ति ऋकारः अस्ति तत्र णत्वं भवति, अतः वयम् अत्र प्रायेण मृण्मयः इति चिन्तयामः। किन्तु तत्र कथं प्रक्रिया भवति? एकं वाक्यमस्ति, गणेशोत्सवे विनायकस्य विग्रहः, कीदृशः विग्रहः पूज्यते? मृण्मयः अथवा मृण्मयः। तत्रैव प्रश्नः। मृत् इत्युक्ते मृत्तिका, मड् अथवा क्ले, तदेव किल पूज्यते। विशिष्य विनायकोत्सवे तत्र स्वर्णस्य वा रजतस्य वा मूर्तिः अस्ति चेदपि मृत्तिकया निर्मितः एव विग्रहः पूजनीयः इति प्रशस्यते। तत्र कः प्रयोगः इति प्रश्नः। मृदः विकारः, अत्र मयट् प्रत्ययः, मेड ऑफ मृत् इत्यर्थे तत्र तद्धितः मयट् प्रत्ययः अस्ति। मृदः विकारः इत्यर्थे मृद् इति मृत् मृदौ मृदः, मृद् इति दकारान्तः स्त्रीलिङ्गशब्दः, मयट् इति तद्धित प्रत्ययः। सूत्रम् अत्र अस्ति, अस्माकं नापेक्ष्यते सूत्रं, किन्तु अस्ति। इदानीं किं कृतम् अस्माभिः? मृद् मय इति स्थिते प्रत्यये भाषायां नित्यम् इति वार्तिकेन दकारस्य नकारः कृतः, मृन्मय इति जातम्। कुत्र अस्ति वार्तिकं? वार्तिकस्य संख्या तु सूत्रसंख्या एव। यस्मिन् सूत्रे वार्तिकं पठ्यते सा एव संख्या वार्तिकस्यापि स्वीक्रियते। अष्टमाध्याये चतुर्थपादे इदं सूत्रमस्ति, 45 सूत्रम्। णत्वं कथं करणीयं? यदि अस्माभिः तत्र णकारः करणीयः, तत्रापि वार्तिकमस्ति, ऋवर्णान्नस्य णत्वं वाच्यम् इति। ऋकारात् परस्य नकारस्य स्थाने णत्वं भवति। रसाभ्यां नोणः समानपदे इति अष्टमाध्यायस्य चतुर्थपादे प्रथमं सूत्रं। र रेफशकाराभ्यां परस्य नस्य णत्वं भवति इति तेन सूत्रेण उच्यते। तत्रैव वार्तिकमपि अस्ति, ऋवर्णः ऋकारः अस्ति चेदपि णत्वं भवति। तस्य संख्या भवति अष्टमाध्यायस्य चतुर्थाध्याये प्रथमं सूत्रम्। So this is the sutra by which we have to convert the nakara to unakara. But as you can see very clearly, 8.4.45, the anunasika adesha is asiddha to natva. Natva drishtya atra kimasti mridmaya, tatra nakaraha eva nasti. नकारः नास्ति चेत् नत्वस्य प्रसङ्गः नास्ति। अतः अयम् अनुनासिकादेशः असिद्धः। सो णत्वदृष्ट्या नकारादेशः असिद्धः, अतः अत्र णत्वं न भवति, मृन्मयः इत्येव साधुरूपम्। गणेशोत्सवे विनायकस्य मृन्मयः विग्रहः अस्माभिः भक्त्या पूज्यते इति असिद्धत्वस्य इदमेकं सरलम् उदाहरणम्। There are many applications of the structuring. Why has he placed those sutras or prakaranas in that particular order? So this is an example, right? So the question is, can we convert this nakara to nakara using
Rivarnanasya natvam vachyam? The answer is no, because the nakara itself is asiddha. The nakara is derived by pratyaya bhashayam nityam, which is a later sutra in the Tripadi. So 841 does not recognize the change carried out by 8445. So as far as it is concerned, there is only dakara and it doesn't have any job. If there is no nakara, there is no question of natva. It's like, as I said that day, it's like a conveyor belt. So when this mridu maya is passing through the Tripadi conveyor, it first stops at Rivarnanasya natvam vachyam, which says there is no nakara, so I have no job. So it sends it ahead. Later on, that dakara is converted to nakara, but then it cannot come back and it cannot convert it to nakara. अतः अत्र मृन्मयः इत्येव साधुरूपं भवति. अस्तु, अत्र समाप्यते. अत्र एकम् उद्घोषणमस्ति. प्लीज नोट the exercise discussion session अभ्यास चर्चा वर्गः तस्य समये किञ्चित् परिवर्तनम् अस्ति. Only the exercise discussion session. This is not for the regular classes. Regular classes will happen at the regular time, which is 6:30 to 7:30 as usual. Only the Sunday evening discussion session, instead of 6:30 to 7:30, it will happen between 8 to 9 p.m. Indian time. So moved ahead by 1.5 hours only for the month of May. May मासे अभ्यास चर्चा सत्रं भानुवासरे सायंकाले 8:00 9:00 भविष्यति. So we have some other course classes which have been some special sessions which have been scheduled. Because of that, only the exercise discussion session, the timings are changing from the day after tomorrow, May 2nd. So asmat bhanuvasarad arabhya bhanuvasarasya vargah May mase, there are I think 5 Sundays in May. So only for the month of May, the sessions will happen from 8 to 9 p.m. After that, we will revert to the usual time. Okay. So abhyasaha, it's very similar to what we have done earlier. Okay. अत्र समापयामः. मङ्गलं करोमि. यदि प्रश्नाः सन्ति पृच्छन्तु. येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं. पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्. There is a question. Trinetra, is this another example? No. I mean, the asiddhatva operates only where the nakara is derived by a later sutra. Like in Mrinmaya, the nakara is not there originally. It is coming by the Anunasika Sandhi. Whereas in Trinetra, the nakara is already there. Netra ityeva shabdah. So there it is basically samanapade. Rashabhyam nonaha samanapade. The basic rule for natva is that the nimitta and nakara should be in the same word. So tri is a different pada and netra is a different pada. So that is why we don't have the natva there. And that has nothing to do with asiddhatva itself. Is the gmin pratyaya makaradi pratyaya? No, it is gakaradi. There is gmin. Vagmi ityatra gakara dvayam asti. So there is actually vag
वाक् इत्यत्र जष्ट्वेन वाग् इति भवति, प्रत्यये अपि एकः गकारः अस्ति, अतः तत्र गकारद्वयं भवति वाग्मी इति। सो तत्र अनुनासिकः प्रत्ययस्य आदौ नास्ति। अन्ये केऽपि प्रश्नाः? We don't see this form of Vagmi often. Well, this is the correct form. So if you look at that Shuddhi Kaumudi book, so we generally write it with a single gakara, but it is actually it has the Vagmi ityatra gakara dvayam asti. Varnamelanameva tatra anyat kimapi karyam nasti. What is mayat pratyaya? Mayat iti tadhita pratyayah. यदा वयं तद्धित प्रत्ययानां विषये पठामः तदा ज्ञायते भिन्नेषु अर्थेषु तः प्रत्ययः भवति. So generally it means something which is made of. So mrinmayah means something which is made by transforming or modifying mud ityarthah, or something which is in the form of say chit, chinmaya ityadi. भिन्नाः अर्थाः भवन्ति. अस्तु, अत्र समापयामः. अग्रे भानुवासरे अभ्यासवर्गः 8 वादने भविष्यति. सोमवासरे पाठः 5:30 वादने.